कर्तासि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खल्विदं ब्रह्मास्मि साक्षादात्मा नित्यमृतं वच्मि सत्यं वच्मि आत्माम वक्तारम् श्रोतारम् अवधातारम् अवधातारम् अवानुचनो शिशो शाततौ पुरस्सतौ तलाततौ दक्षिणाततौ चोर्ध्वाततौ अधरतः सर्वमां पाहि पाहि समन्तात् त्वं वाङ्मय स्वञ्जन्मय त्वमानन्दमय समृमय त्वं सच्चिदानन्दादित्योऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमय विज्ञानमयसि सर्वं जगदं तत्त्वो जायते सर्वं जगदं त्वत्तस्तिष्ठति सर्वं जगदं त्वयि लयमेषति सर्वं जगदं त्वयि प्रत्येति त्वं भूमिरापो नलो नीलो नभः त्वं चत्वारि वाक्पदानि त्वं गुणत्रयतीता त्वं देहत्रयतीता त्वं कालत्रयतीता त्वं मूलाधारसितो नित्यं त्वं शक्तित्रयात्मकत्वं योगुणधयन्ति नित्यं त्वं ब्रह्मा त्वं विष्णु त्वं रुद्रस्त्वं इन्द्रस्त्वं अग्निस्त्वं वायुस्त्वं सूर्यस्त्वं चतुर्वाद्वः ब्रह्म भूर्भुवः सर्वमगणादीन् पूर्वोच्चार्य वर्णादीन् तदनन्तरनुस्वार परतरार्धेन तुलसितं तारेण रुद्धमे तत्त्वमनुस्वरूपं ककार पूर्वरूपम् आकार मध्यमरूपम् अनुस्वार शान्तिरूपम् इन्दुरुत्तरूपं नादसन्धानं संहिता सन्धि सैषा गणेश विद्या गणकृषिणी चिरुत गायत्री छन्दा गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधरं रथं च वरदं सर्वविभ्राणं मूषकध्वजम् रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धान्युक्ताङ्गं रक्तपुष्पैः सुपूजितं भक्तानुकम्पिनं देवं जगत्कारणमच्युतमाविर्भूतं सृष्टादौ प्रकृते पुरुषात् परम् एवं ध्यायित्यो नित्यं स योगिनामरः नमो व्रातपते नमो गणपते नमो प्रमदपते नमस्ते सुलम्बोदरायै एकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः।